అందరికీ నమస్కారం నా పేరు కేఎన్ శశికళ అనంతపూర్ నేను ఈరోజు అన్నమాచార్య వరకు ఇతను పాడుతున్నాను నాకు ఈ అవకాశం కలిగించిన నానామృతం యూట్యూబ్ ఛానల్ వారికి కృతజ్ఞతలు తెలుపుతున్నాను మాధవా కేశ मधुसूदना विष्णुश्रीधरापदनकं चिन्तयामि योऽयं माधवकेशव मधुसूदना विष्णुश्रीधरापदनकं चिन्तयामि योऽयं वामन गोविन्द वासुदेव प्रजुम्ना राम रामकृष्ण नारायणाच्युत वामनगोविन्द वासुदेव प्रज्म्ना राम रामकृष्ण नारायणाच्युत दामोदरानिरुद्ध दैवपुण्डरी दामोदरानिरुद्ध दैवपुण्ड नामत्रयादिश नमो नमो नाम त्रयादिश नमो नमो माधवाकेशव मधुसूदनं विष्णुश्रीधरापदरकं चिन्तयामि योऽयं पुरुषो उत्तमा पुण्डरी काक्षदिव्यहरिसङ्कर्षणा अदोक्षजा पुरुषोत्तमा पुण्डरी काक्षदिव्यहरिसङ्कर्षणा अदोक्षजा नरसिंहषिकेशनगदराद्रिविक्रमा नरसिंहषिकेशनगदराद्रिविक्रमा रक्ष जय जय सेवे रक्ष जय, जय सेवे माधवा केशव मधुसूदना विष्णु श्रीधरापगरकं चिन्तयामि यो महित जनादन मत्स्यकूर्मावरा सहज भागव बुद्ध कल्की महित जनादन मत्स्यकूर्मरा सहज भार्गव बुद्ध जयतुर्गक विज्ञान श्री वेकटेशुभक वि रम् अहमिह तव अनिशं भजामि अहमिह तव अनिशं भजामि माधवा केशव विष्णु मधुसूदना विष्णुश्रीधरापजनकं चिन्तयामि योऽयं माधवा केशव മധുസൂദന വിഷ്ണു ശ്രീധരാപദനകം ചിന്തയാമിയോയം ചിന്തയാമയം ചിന്തയാമിയോയം ധന്യവാദ